ओम शुक्लां वरदं विष्णुं शशिवर्णं चतुर्पुजं प्रसन्नवदनं ध्यायै सर्वविग्नोपशान्तये ओम महालक्ष्मी देवी के जय ओम प्रकृतिै नमः ओम विृक्तै नमः ओम विद्याये नमः ओम सर्वभूतहितप्रदायै नमः ॐ सत्तायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाचे नमः ॐ पद्मालयायै नमः ॐ पद्माय नमः ॐ शचये नमः ॐ स्वाहायै नमः ॐ स्वदायै नमः ॐ सुदाय नमः ॐ धन्यायै नमः ॐ हिरण्मयै नमः ॐ लक्ष्म्यै नमः ॐ नित्यपुष्टायै नमः ॐ विभावर्यै नमः ॐ आदित्यै नमः ॐ ॐत्यै नमः ॐ दीप्तायै नमः ॐ वसुधाय नमः

ओम अशोकाय नम नमः, अमृताय लोकशोक ओं दीप्ताय ओम धर्म लोकशोकनाशिन्मनल नमः, ओम करुणा नमः, ओम लोकमात्रे नमः ओम पद नमः, ओम ओं नमः ॐ पद्माक्ष्यै नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुख्यै नमः ॐ पद्मनाभप्रियायै नमः ॐ रमायै नमः ॐ पद्ममालाधराय नमः ॐ देव्यै नमः ॐ पत्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पुण्यगन्धाय नमः ॐ सुप्रसन्नाय नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रभायै नमः ॐ चन्द्रवदनाय नमः ॐ चन्द्रायै नमः ओम ओ नमः नम ओं चुर्भुजा नम ओं चंद्रूपा नम ओं इंदिराय नम ओं इंदुशीतलाय नम ओं आहलादजन्य नम ओं पुष्ट्य नम ओं शिवाय नम ओं शिवकर्य नम ॐ सत्यै नमः ॐ विमलायै नमः ॐ विश्वजनन्यै नमः ॐ दुष्ट्यै नमः ॐ दित्र्यनाशिन्यै नमः ॐ प्रीतिपुष्करिण्यै नमः ॐ शान्तायै नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ श्रय नमः

धनधान्यकर्य नमः ॐ सित्तये नमः ॐ स्रैणसौम्याय नमः ॐ शुभप्रदायै नमः ॐ नृभवेश्मगदानन्दाय नमः ॐ वरलक्ष्म्यै नमः ॐ वसुप्रदायै नमः ॐ शुभायै नमः ॐ हिरण्यप्रकारायै नमः ॐ समुद्रधनयायै नमः ॐ जयायै नमः ॐ मङ्गलादेव्यै नमः ॐ विष्णुवक्षस्थलस्थिताय नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाक्ष्यै नमः नारायणसमाश्रितायै नमः ॐ दरित्र्यंशिन्यै नमः ॐ देव्यै नमः ॐ सर्वोपत्रववारिण्यै नमः ॐ नवदुर्गायै नमः ॐ महाका नमः ॐ ब्रह्माविष्णुशिवात्मिकायै नमः ॐ त्रिकालज्ञानसम्पन्नाय नमः ॐ भुवनेश्वर्यय नमः ॐ महालक्ष्मष्टोत्तरसदरामावलस्तोत्रं शुभमस्तु